सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवत महापुराणं नान्गावद् स्कन्दम् अथ 12 मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैशसाद् अपेतमन्युं भगवान् धनेश्वरः तत्रागतश्चारणयक्षकिन्नरैः संस्तूयमानोऽभ्यवदत् कृताञ्जलिं दनध उवाच भो भोः क्षत्रियदायाध परितुष्टोऽस्मि ते नघ यस्त्वं पितामहादेशाद् वैरं दुस्त्यज मध्यजः न भवानवदीध्यक्षान् न यक्षभ्रातरं तव काल एव हि भूतानां प्रभुरव्ययभावयोः अहं त्वमित्यपार्थाधीः अज्ञानत्पुरुषस्य हि स्वाप्नी वा भात्याध्यानाद् यया बन्धविपर्ययो तद्गच्छ ध्रुवभद्रं ते भगवन्तम् अदोक्षजम् सर्वभूतात्मभावेन सर्वभूतात्मविग्रहं भजस्व भजनीयाङ्घ्रिम् अभवाय भवच्चिदं युक्तं विरहितं शक्या गुणमय्यात्ममायया वृणीहि कामं नृपयन्मनोगतं मत्तस्त्वम् उत्थानपदे विशङ्कितः वरं वरार्हाम्बुजनाभपादयोः अनन्तरं त्वां वयमङ्गशुश्रुम मैत्रेयोवाच स राजराजेन वराय चोदितो ध्रुवो महाभागवतो महामतिः हरोसवव्रे चलितां स्मृतिं यया तरत्ययत्नेन धुरत्ययं तमः तस्य प्रीतेन मनसा तां दत्वैटविडस्ततः पश्यतोऽन्तर्दधे सोऽपि स्वपुरं प्रत्यबध्यत अताय जतयज्ञेशं क्रतुभिर्भूरि दक्षिणैः द्रव्यक्रिया देवतानां कर्म सर्वात्मन्यच्युते सर्वे तीव्रौघां भक्तिम् उद्वहन् ददर्शात्मनि भूतेषु तमेवावस्थितं विभुं तमेवं शीलसम्पन्नं ब्रह्मण्यं दीनवत्सलं गोप्तारं धर्मसेतूनां मेनिरे पितरं प्रजाः 37 वर्षसहस्रं शशास क्षितिमण्डलं भोगैः पुण्यक्षं कुर्वन् अभोगैरशुभक्षयम् एवं बहुसवं कालं महात्मा विचलेन्द्रियः त्रिवर्गोपैकं नीत्वा पुत्रायाधानृपासनं मन्यमान इदं विश्वं मायारचितमात्मनि अविद्यारचितस्वप्न गन्धर्वनगरोपमम् आत्मस्य पत्न्य सुहृदो बलं रुद्धकोशम् अन्तःपुरं परिविहार भुवश्चरम्याः भूमण्डलं जलधिमेकलमाकलय्य कालोपसृष्टम् इति स प्रययौ विशालां तस्यां विशुद्धकरणः शिववार्विघाह्य बद्ध्वासनं जितमरुन्मनसा हृताक्षः स्थूले दधार भगवत्प्रतिरूपयेतद् ध्यायंस्तदव्यवहितो व्यसृजत् समादौ भक्तिं हरो भगवती प्रवहन्नजस्रम् आनन्दबाष्पकलया मुहुरर्ध्यमानः विक्लिद्यमानहृदयः पुलकाचिताङ्गो आत्मानमस्मरद साविति मुक्तलिङ्गः सदधर्ष विमानाघ्र्यं नभसोऽवतरद्ध्रुवः विभ्राजयद्धश दिशो राकापतिं युवोदितं तत्रानुदेव प्रवरौ चतुर्भुजौ श्यामौ किशोरौ अरुणाम्बुजेक्षणौ स्थितावष्टभ्य गदां सुवाससौ किरीटहाराङ्गदचारुकुण्डलौ विज्ञायता उत्तमगाय किङ्करौ
अभ्युदितः साध्वसविस्मृतक्रमः न नामनामानि गृह्णन्मधुद्विषः पार्षत्प्रधानाविति संहताञ्जलिः तं कृष्णपादाभिनिविष्टचेतसं भक्ताञ्जलिं प्रश्रयनं रकन्धरम् सुनन्दनन्दा उपसृत्य सस्मितं प्रत्युचतु पुष्करणाभसम्मतौ सुनन्दनन्दाऊचतुः भो भो राजन् सुभद्रं ते वाचं नो वहितः शृणु यः पञ्चवर्षस्तपसा भवान् देवम् अतितृपते तस्या किल जगद्धातुः आवां देवस्य शार्ङ्गिणः पार्षदाविह सम्प्राप्तौ नेतुं त्वां भगवत्पदम् सुदुर्जयं विष्णुपदं जितं त्वया यत्सूरयो प्राप्य विचक्षते परम् आतिष्ठ तच्चन्द्रदिवाकराधयो ग्रहक्षताराः पर्यन्ति दक्षिणम् अनास्तितं ते पितृभिः अन्यैरप्यङ्गकैः चित् आतिष्ठ जगतां वन्ध्यं तद्विष्णोः परमं पदम् एतद्विमानप्रवरम् उत्तमश्लोकमौलिना उपस्थापितमायुष्मन् अधिरोढुं त्वमर्हसि मैत्रेय उवाच निशम्य वैकुण्ठनियोज्य मुख्ययोः मधुच्युतं वाचमुरुक्रमप्रियः कृताभिषेकः कृतनित्यमङ्गलो मुनीन् प्रणम्याशिषमभ्यवादयत् परिज्ञाभ्यर्च्य तिष्ण्याग्रयम् पार्षदौ अभिवन्द्य च इयेष तदधिष्ठातुं बिभ्रद्रूपं हिरण्मयम् ततोत्थानपदः पुत्रो ददर्शान्तकमागतम् मृत्योर्मूर्ध्नि पदं दत्त्वा आरुरोहाद्भुतं गृहम् तथा दुन्दुभयो नेदुः मृदङ्गपणवादयः गन्धर्वमुख्याः प्रजगुः पेतुः कुसुमवृष्टयः स च स्वलोकमारोक्ष्यन् सुनीतिं जननीं ध्रुवः अन्वस्मरधगं हित्वा दीनां यास्ये त्रिविष्टपम् इति व्यवसितं तस्य व्यवसाय सुरोत्तमौ दर्शयामास दुर्देवीं पुरो यानेन गच्छतीं तत्र तत्र प्रशंसद्भिः पतिवैमानिकैः सुरैः अवकीर्यमानो ददृशे कुसुमैः क्रमशो ग्रहान् त्रिलोकीं देवयानेन सोऽतिव्रज्य मुनीनपि परस्ताद्य ध्रुवगतिः विष्णोः पदमथाभ्यगात् यद्भ्राजमानं स्वरुचैव सर्वतो लोकास्त्रयो ह्यनुविभ्राजन्त एते येनाव्रजन् जन्तुषु येनानुग्रहा व्रजन्ति भद्राणि चरन्ति येनिशम् शान्ताः समदृशुद्धाः सर्वभूतानुरञ्जनाः यान्त्यञ्जसाच्युतपदम् अच्युतप्रियबान्धवाः इत्युत्थानपदः पुत्रो ध्रुवः कृष्णपरायणः अभूत्रयाणां लोकानां चूडामणिरिवामलः गम्भीरवेगो निमिषं ज्योतिषां चक्रमाहितं यस्मिन् भ्रमति कौरव्य मेढ्याम् इव गवां गणः महिमानं विलोक्यास्य नारदो भगवान् ऋषिः आतोध्यं वितुदन् श्लोकान् तद्रेगायत् प्रचेतसाम् नारद उवाच
नूनं सुनीतेः पतिदेवतायाः तपः प्रभावस्य सुतस्य तां गतिं दृष्ट्वाभ्युपायानपि वेदवादिनो नैवादिगन्तुं प्रभवन्ति किं नृपाः यः पञ्चवर्षो गुरुधारवाक्षरैः भिन्नेन यातो हृदयेन धूयता वनं मदादेशकरोजितं प्रभुं जिगाय तद्भक्तगुणैः पराजितम् यः क्षत्रबन्धुर्भुवि दस्यादिरूढम् अन्वारुरुक्षेदपि वर्षपूगैः षट्पञ्चवर्षो यदहोभिरल्पैः प्रसाद्य वैकुण्ठमवाप तत्पदम् मैत्रेयोवाच एतत्ते अभिहितं सर्वं यत्पृष्टोऽहमिह त्वया ध्रुवस्योद्धामयशसश्चरितं सम्मतं सताम् धन्यं यशस्यामायुष्यं पुण्यं स्वस्ययनं महत् स्वर्ग्यं द्रव्यं सौमनस्यं प्रशस्त्यमघमर्षणम् श्रुत्वैतच्छ्रद्धया भीक्ष्णम् अच्युतप्रियचेष्टितं भवेद्भक्तिर्भगवती यया स्यात् क्लेशसंक्षयः महत्त्वम् इच्छतां तीर्थं श्रोतुशीलादयो गुणाः यत्र तेजस्तदिच्छूनां मानो यत्र मनस्विनां प्रयतः कीर्तयेत् प्रातः समवाये द्विजन्मनां सायं च पुण्यश्लोकस्य ध्रुवस्य चरितं महत् पौर्णमास्यां सिनीवाल्यां द्वादश्यां श्रवणोत्तवा दिनक्षये व्यतिपाते सङ्क्रमेऽर्कधिनेऽपि वा श्रावयेत् श्रद्धधानानां तीर्थपादपदाश्रयः नेच्छं तत्रात्मनात्मानं सन्तुष्ट इति सिद्ध्यति ज्ञानमज्ञाततत्त्वाय यो दद्यात् सत्पथिमृतं कृपाळोर्दीननाथस्य देवास्तस्यानुगृह्णते इदं मया ते विहितं कुरुद्वः ध्रुवस्य विज्ञातविशुद्धकर्मणः हित्वार्भकः क्रीडनकानि मातुः गृहं च विष्णुं शरणं यो जगाम सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे ध्रुवचरित नाम 12 अध्यायः।